ओम. संस्कृत मुद्गल पुराण खंड 9 योगचरितम अध्याय 10वा चित्तभूमी निरोधेन विभूतियोगम. श्री गणेशाय नमः. दक्ष उवाच. विभूतिर्वद योगीश गणेशस्य महात्मनः या ज्ञात्वा ताः समाराध्य गणेशज्ञो भवेन्नरः. मुद्गल उवाच. अपारा गणनाथस्य विभूतयो न संशयः तान् शक्ताः कथयितुं भवन्ति शङ्करादयः. क्षणे क्षणे गणेशानो नानाखेलपरायणः विभूतिभिर्जगत्सर्वं भावयति परात्परः. लोकेषु तत्त्वमुख्येषु जगत्सु ब्रह्मसु प्रभोः ये श्रेष्ठास्तस्य ते सर्वे विभूतिपदधारकाः. कल्पे कल्पे विभूतीनाम अवतारा असंख्यकाः गणेशस्य तथा दक्षतान् वक्तुं कः श्रमो भवेत्. अतः संक्षेपतस्तुभ्यं कथयिष्यामि ताः शृणु. विभूतिर्गणनाथस्य नानासिद्धिप्रदायिनी जगत्सु ब्रह्मसु प्राज्ञ योगरूपो गजाननः. कथं न भिन्नभावाख्यं वर्तते वर्णयाम्यहं. मायाभ्यां संयुतः सोऽपि नानावेशप्रधारकाः. अयोगिनामिदं हृद्यं सत्यं सौभासते सदा. मायायुक्तप्रभावेण किं किं गजाननस्य च न सम्भवेदहं माया समाश्रित्य वदामि ताः. कलांशाः कलया युक्ताः कलांशांशाः कलात्मकाः तेषामंशधरा ये ते सर्वे विभूतिधारकाः. एवमेव गणेशानः पृष्ठश्च नारदेन सह जगात्ताः शृणुष्व त्वं विभूतिपरमाद्भुताः. श्री गणेश उवाच. पूर्णो योगेषु सर्वेषु चित्तरोधमयः परं मायाहीनप्रभावाणामयोगोऽहं महामुने. स्वानन्दो निजभूतेषु तुर्येष्वयक्तसंज्ञितः आनन्दसमभावेषु जीवेष्वात्मा मञ्जसा. नानाभेदेषु ब्रह्माहं सद्रूपप्रधारकं सत्येषु साङ्ख्यरूपोऽहं बोधाखेलकरेषु च. देहाभिमानयुक्तेषु सदैकोऽहं महामते. देहेषु बिन्दुरूपोऽहं चेतनासु गणेश्वरः. कोशेष्वानन्दकोशोऽहं विज्ञानं सूक्ष्मजातिषु. विवेकेषु महाश्चाहं चालकेषु समीरणः. स्थूलश्वन्नस्वरूपोऽहं समष्टिषु तथेश्वरः. व्यष्टिषु प्राज्ञरूपोऽहमणुषु च महाविराट्. इन्द्रियेषु मनश्चाहं भूतेष्वाकाशसंज्ञितः. तन्मात्राणमहं शब्दो ज्ञाताहं देवतासु च. तत्त्वेषु विविधेष्वेव महत्तत्त्वमहं परं. गुणेषु गणपोऽहं तु पालकेषु जनार्दनः. हरः संहारकर्तॄणां
स्रष्टट्टनां प्रपीतामहः कर्मणां मर्यमात्माहं मोहकानां च शक्तिका देवानां मघवाहं तु आदित्यानां विनायकः तेजसां भानुरूपोऽहं पृतेषु विधुपरः अग्निः प्रतापदेष्वेव धर्मः समप्रवृत्तिषु यमो यमवतां चाहं रक्षसां निरृतिः स्वयं जलेषु वरुणोऽहं तु बलवत्सु समीरणः निधीनां धनदाताहं रुद्राणां शङ्करः प्रभु कामो धनुर्धराणां च रतिर्भोगेषु भोगदा नागेशानामहं शेषः सर्पाणां तक्षकः स्वयं नागानां वासुकिर्नाम जम्बुर्द्वीपेषु सर्वदा स्वादुदकः समुद्राणां पर्वतेषु हि मेरुकः पितॄणां यमरूपोऽहं वृक्षेषु क्षमिकामता देववृक्षेषु मदारस्तरूणां कामदायकः धेनूनां कामधेनुर्या दुर्वाचौषधिषु प्रभुः पक्षिषु तु मयूरोऽहं मृगाणां सिंहरूपधृक् मासानां श्रावणश्चाहं चौराणां मूषकाधिपः वाहनेष्वश्ववाहोऽहं सिद्धैश्वर्यदेषु च विद्यासु बुद्धिरूपोऽहं चित्तं प्रकाशकारिणाम् अहं मनश्वेगानां मोहदेष्वभिमानकः नराधिपो नराणां तु वर्णेषु ब्राह्मणो ययम् आश्रमेषु तुरीयोऽहं पोषकेषु गृहस्थकः त्यागिनामवधूतोऽहं तिथीनां च चतुर्थिका प्रजापतिषु दक्षोऽहं ब्रह्मर्षिषु भृगुस्तथा नारदो दैवतर्षीणां दत्तो वधूतरूपिणां कपिलस्तत्त्वविज्ञानां योगिनां शुक एव यः जनकोऽहं विदेहानां निस्सङ्गेषु महामुने सनकादय एवाहं ज्ञानीनां बादरायणः वसिष्ठः कर्मकर्तॄणां गाणपत्येषु मुद्गलः भृशुण्डी चैकनिष्ठेषु ब्रह्मिष्ठानां बृहस्पति अन्नानां तिलरूपोऽहं गव्यानां घृतमञ्जसा मधुसर्वरसानां च मकरो जलजात्मनां कौमण्डली नदीनां च तीर्थेषु गाणपं परं क्षेत्राणां मयूरक्षेत्रं काशीराजः सर्वबुद्धिषु मयूरेशोऽवताराणां गार्ग्यम् उपासकात्मनां ज्ञाननिष्ठेषु सर्वेषु कृत्समदोहमेव च सुबोधौ दैत्यजातीनां ज्ञानारिर्द्वेषकारिणां दुर्जयेषु महश्चाहं वर्णेषु ओङ्कार एव सः शुक्रोऽहं भाविकेष्वेव त्रिशिराः शुद्धचेतसाम् उपदेशप्रदातॄणां याज्ञवल्क्यः प्रतोपवान् पौराणिकेषु सूतोऽहं श्रोतॄणां शौनको मुनिः सेनानीनामहं स्कन्दो विष्णुर्यशस्विनामहं पापेष्वनृतरूपोऽहं
कलहो भेदधारिणां प्राप्तिषु लोभरूपोऽहं मणीनां चिन्तितार्थदः ज्ञानं पवित्रं भावानां सामगायकधर्मिणां वेदेष्वथर्वसंज्ञोऽहं शस्त्रेषु परशुः परः निर्लेपानामहं साक्षी राजश्रीषु गजस्तथा विषयोभ्रान्तिदानां च रम्भायप्सरसामहं गन्धर्वाणां चित्ररथो वैद्यानां वैद्यनायकः धन्वन्तरिस्तु भिषजां समुद्रः सरसात्मनां स्तोत्रसां जाह्नवी विप्र मन्त्राणामेकवर्णजः सूक्तेषु ब्रह्मणस्पत्यं यज्ञेषु ज्ञानरूपधृक् प्राणेषु तु समानोऽहं शक्तिमतामहं बृहदारण्यकं विद्धि नानापनिषदां परं शास्त्रेषु योगशास्त्रं च पुराणेषु च मोद्गलम् अरण्यानां महारण्यं दण्डकाख्यमहं परं नियन्त्रणामहं दण्डो मायाहं भावकारिणां स्मृतीनां याज्ञवल्क्यस्य स्मृतिरेव परामता गायत्री छन्दसां विप्र स्वानन्दो नगरात्मनां व्याकरणमङ्गभूतेषु कलासु योगताययं नितिद्येषु तथा काव्यो वृक्षभो भूमिधारिणां नन्दिकेशो गवां चाह दग्नो भैरवभाविनाम् एवं नानाविधाकारा विभूतिर्गणपस्य या कथितुं नैव शक्या सा सारा कथिता मया यज्ञश्रेष्ठतमं विप्र सा विभूतिर्न संशयः लोकेषु गणराजस्य तां भावय विशेषतः। मुद्गल उवाच एवमुक्ता गणेशानो विरराम प्रजापतेः नारदस्त्वं प्रणम्यैव जगां तादृशोऽभवत् य इमां श्राव्य ये दक्ष शृणुयाद्वा प्रयत्नतः नमोऽहं स लभेत् क्वापि ज्ञात्वा सामर्थ्यजम्मः अपारमहिमायुक्ता जीवाश्च परमेश्वरः ते सर्वे विघ्नराजस्य विभूतिपदधारकाः एहं ज्ञात्वा गणेशानं ये भजन्ति मनीषिणः ते सर्वे ब्रह्मभूतांश्च भविष्यन्ति प्रजापते। ओम तत्सदिति श्रीमदान्ते पुराणोपनिषदि श्रीमन्मौद्गले महापुराणे नवमे खण्डे योगचरिते मुद्गलदक्षसंवादे योगामृतार्थशास्त्रे चित्तभूमिनिरोधेन विभूतियोगो नाम 10मोऽध्यायः इति योगगीतासूपनिषत्सु सुगमासु 6ठोऽध्यायः।